धन्यात्मन् नमस्ते। प्रादेशिक हिंदू संघानां शाक्तीकरणं संयोजनं तद्वारा इंग्लैंड निवासी हिंदूनां भारतीय हिंदूनां च हितम् उद्दिश्य लंडन सद्गमय फाउंडेशन अनेन सत्यमेव जयते इति सांस्कारिक प्रवचन परिपाटी आयोज्यते। अस्मिन् कार्यक्रमे मुख्य अतिथि केरलात् कोळत्तूर् अद्वैता आश्रम मठाधिपति सम्पूज्य श्रीमद् चिदानन्दपुरी स्वामीपादश्च भवति। स्वामिना उन्नीत कार्यक्रमे 500 हैन्दवसङ्घाः विज्ञापितम् अनुमतिम् अतितिष्ठाः भवन्ति। सद्गमय फाउंडेशन अनेन समायोजितं सत्यमेव जयते इत्यस्य परिपूर्णं भागधेयम् अलङ्कर्तुं सर्वान् बन्धुजनान् स्नेहादरपूर्वम् आमन्त्रयामः। जून् मासस्य 6 तिथिं सायं हौसस् आफ् पार्लिमेण्ट् सभागृहे, 7 तिथिं सायं सटन् इत्यत्र, 8 दिने सायं हिंदू महासम्मेलनमिति बर्मिंघम बालाजी मन्दिरस्य सभागृहे, 9 दिने प्रभाते सनातनम् इति परिपाटी ईस्ट हैम इत्यत्र, तथा सायं क्रॉयडन इत्यत्र हिंदू धर्म परिषद इतोपरि ज्ञानविशदाय अस्माकं जालदेशं www.sadgamayafoundation.org एवं वाट्सएप संघं तथा फेसबुक पेज च पश्यताम्। नमस्ते। सत्यमेव जयते नानृतम्। श्रीपतितां समीयुक्ताम्